अथ श्रीकार्तिकेयस्य प्रज्ञाविवर्धनस्तोत्रम् श्रीगणेशाय नमः स्कन्दौ उवाच योगीश्वरो महासेनः कार्त्तिकेयोऽग्निनन्दनः स्कन्दः कुमारः सेनानि स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशः पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशति नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्याविचारणा इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यम् श्रीमत्कार्तिकेयस्तोत्रम् सम्पूर्णम् अथ सरस्वती मन्त्रः नमस्ते शारदे देवि सरस्वतीमतिप्रदे बसत्वं मम जिह्वाग्रे सर्वविद्याप्रदा भव ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो स्कन्दः प्रचोदयात् अथ ध्यानम् स्कन्दध्यानमन्त्रः षडाननम् कुङ्कुमरक्तवर्णम् महामतिम् दिव्यमयूरवाहनम् रुद्रस्य सूनुम् सुरसैन्यनाथम् गुहम् सदाहम् शरणम् प्रपद्ये ॐ श्रीस्कन्दाय नमः ॐ शरवणभवाय नमः ॐ सुब्रह्मण्यस्वामिने नमः ॐ श्री, श्री युक्त कार्तिकेयस्वामिने नमः